श्रीपरमात्मने नमः अथ अष्टादशोऽध्यायः अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् यागस्य च ऋषीकेश पृथक् केशिनिषूदन श्रीभगवानुवाच काम्यानाम् न्यासं सन्न्यासम् कवयो विदुः सर्वकर्मफलत्यागम् प्राहुस्त्यागम् विचक्षणा ्याज्यम् दोषवदित्येके कर्मप्राभुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे निश्चयम् शृणु मे तत्र त्यागे भरतसत्तम त्यागो हि पुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः यज्ञदानतपःकर्म न त्याज्यम् कार्यमेव तत् यज्ञोदानम् तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि सङ्गम् त्यक्त्वा फलानि च पार्थ निश्चितम् मतमुत्तमम् नियतस्य तु सन्न्यासः कर्मणो नोपपद्यते मोहात्तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायक्लेशभया त्यजे स कृत्वा राजसम् त्यागम् नैव त्यागफलम् लभे कार्यमित्येव यत्कर्म नियतम् क्रियतेऽर्जुन सङ्गम् त्यक्त्वा फलम् चैव सत्याः सात्विको मतः न द्वेष्य कुशलम् कर्म कुशले नानुषज्जते यामी मेधावी मेधावीच्छिन्नसंशयः न हि देहभृता शक्यम् त्यक्तुम् कर्माण्यशेषतः यस्तु कर्मफलत्यागि सत्यागीत्यभिधीयते अनिष्टमिष्टम् मिश्रम् च त्रिविधम् कर्मणः फलम् भवत्यत्यागिनाम् प्रेत्य न तु सन्न्यासिनाम् क्वचित् पञ्चैतानि महाबाहो कारणानि निबोधमे सान्ध्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानम् तथा कर्ता करणम् च पृथग्विधम् विविधाश्च पृथक् चेष्टा दैवम् चैवात्र पञ्चमम् शरीरवामनोभिर्यत्कर्म प्रारभते नरः न्याय्यम् वा विपरीतम् वा पञ्चैते तस्य हेतवः तत्रैवम् सति कर्तारम् आत्मानम् केवलम् तु यः पश्यत्यकृतबुद्धित्वान्न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमाल्लोकान्न हन्ति न निबध्यते ज्ञानम् ज्ञेयम् परिज्ञाता त्रिविधा कर्मचोदना करणं कर्म कर्तेति त्रिकर्मसङ्ग्रहः कर्म, कर्म च कर्ता च त्रिधैव गुणभेदतः प्रोच्यते गुणसङ्ख्याने यथावच्छृणुतान्यपि सर्वभूतेषु येनैकम् भावमव्ययमीशते अविभक्तम् विभक्तेषु यज्ञानम् विद्धिसात्विकं पृथक्त्वेन तु यज्ञानम् नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानम् विद्धिराजसम् यत्तु कृत्स्नवदेकस्मिन् कार्ये सक्तमहैतुकम् अधत्वार्थवदल्पम् च तत्तामसमुदारुतम् नियतम् सङ्गरहितम् अफलप्रेत्सुना कर्म यत्तत्सात्विकमुच्यते यत्तु कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तद्राजसमुदारुतम् अनुबन्धम् क्षयं हिंसाम् अनवेक्ष्य च पौरुषम् मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गोऽनहंवादी धृत्युत्साहसमन्वितः सिद्ध्यसिद्ध्योर्निर्विकारः कर्ता सात्विक उच्यते गी कर्मफलप्रेत्सुर्लुब्धो हिंसात्मको शुचिः हर्षशोकान्वितः कर्ता राजसः परिकीर्तितः अयुक्तः प्राकृतः सब्धः शठो नैष्कृतिको रसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धेर्भेदम् धृतेश्चैव गुणतस्त्रिविधम् शृणु रोच्यमानमशेषेण पृथक्त्वेन धनञ्जय प्ररुहृतिं च च कार्याकार्ये भयाभये बन्धम् मोक्षम् च यावेत्ति बुद्धिः सा पार्थसात्विकी यया धर्ममधर्मम् च कार्यम् चाकार्यमेव च अयथावत्प्रजानाद् हि बुद्धिः सा पार्थराजसि अधर्मम् धर्ममिति या मन्यते तमसावृता सर्वार्थान्विपरीतांश्च बुद्धिः सा पार्थतामसी धृत्या धारयते मनः प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः सा पार्थसात्विकी यया तु धर्मकामार्थान् धृत्या धारयतेऽर्जुन प्रसङ्गेन फलाकाङ्क्षी धृतिस्सा पार्थराजसी यया स्वप्नम् भयम् शोकम् विषादम् मदमेव च न विमुञ्चति दुर्मेधा दृतिः सा पाततामसि सुखम् विदानीम् त्रिविधम् शृणु मे भरतर्षभ अभ्यासाद्रमते यत्र दुःखान्तम् च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमम् तदत्सुखम् सात्विकम् प्रोक्तम् आत्मबुद्धिप्रसादजम् विषयेन्द्रियसंयोगात् यत्तदग्रे मृतोपमम् परिणामे विषमिव तत्सुखम् राजसंस्कृतम् यदग्रे चानुबन्धे च चा सुखम् मोहनमात्मनः निद्रालस्य प्रमादोत्थम् तत्तामसमुदारुतम् न तदस्ति पृथिव्याम् वा दिवि देवेशु वा पुनः सत्त्वम् प्रकृतिजैर्मुक्तम् यदेभिः स्यात्त्रिभिर्गुणैः ब्राह्मणक्षत्रियमिषां शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभावप्रभवैर्गुणैः श्रमोदमस्तपः शौचम् शान्तिरार्जवमेव च ज्ञानं विज्ञानमास्तिक्यम् ब्रह्म स्वभावजम् शौर्यं तेजो जो धृतिर्दाक्षं युद्धे चाप्यपलायनम् दानमीश्वरभावश्च क्षात्रम् कर्म स्वभावजम् कृषिकौ रक्ष्यवाणिज्यम् भैष्यकर्मस्वभावजम् परिचर्यात्मकम् कर्म शूद्रस्यापि स्वभावजम् े स्वे, स्वे कर्मण्यभिरतः संसिद्धिम् लभते नरः स्वकर्म निरतःसिद्धिम् यथा विन्दति तच्छृणुजः प्रवृत्तिर्भूतानाम् येन सर्वमिदम् ततम् स्वकर्मणात्मभ्यर्चसिद्धिम् विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठिता स्वभावनियतम् कर्म कुर्वन्नाप्नोति किल्बिषम् सभजम् धर्म कौन्तेय स दोषमभिनत्यजेत् दोषेण धूमेनाग्निरिवावृता असक्तबुद्धिः सर्वत्र जितात्मा विगतः स्पृहः नैष्कर्म्यसिद्धिम् परमाम् सन्न्यासेनाधिगच्छति सिद्धिम् प्राप्तो यथा ब्रह्म तथाप्नोति निबोधमे समासे नैव कौन्तेयनिष्ठाज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो धृत्यात्मानम् नियम्य च शब्दादीन् विषयान्स्त्यक्त्वा रागद्वेषौ युधस्य च विविक्तसेवीलघ्वाशीयतमाकायमानसः ध्यानयोगपरो नित्यम् वैराग्यम् समुपाश्रितः अहङ्कारम् बलम् दर्पम् कामम् क्रोधम् परिग्रहम् विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतः प्रसन्नात्मा न शोचति न काङ्क्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते पराम् क्त्या मामभिजानाभियावान्यश्चास्मि तत्त्वतः ततो वाम् तत्त्वतो ज्ञात्वा भिषते तदनन्तरम् सर्वकर्माण्यपि सदा कुर्वाणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतम् पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमुपाश्रित्य मच्चित्तः सततम् भव मच्चित्तः सर्वदुर्गाणि करिष्यसि अथ चेत्त्वमहङ्कारान्न श्रोष्यसि विनंशसि यदहङ्कारमाश्रित्य न योत्स्य इति मन्यसे मिथ्यैष व्यवसायस्ते प्रकृतिस्त्वाम् नियोक्षति स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुम् नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् श्वरः सर्वभूतानाम् रुद्देशेऽर्जुनतिष्ठति भ्रामयन् सर्वभूता नियन्त्रारूढा निमायया तमेव शरणम् गच्छ सर्वभावेन भारत तत्प्रसादात् पराम् शान्तिम् स्थानम् प्राप्स्यसि शाश्वतम् इति ते ज्ञानमाख्यातं गुह्याद्गुह्यतरं मया विमृश्यैतदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमम् भूयशृणु मे परमं वचः इष्टोऽसि मे दृढमिति ततो वक्ष्यामि ते मन्मना भवमद्भक्तो मद्याजी माम् नमस्कुरु मा मे सत्यम् ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकम् शरणम् व्रज अहम् त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः े नातपस्काय नाभक्ताय कदाचन न ना चाशुश्रूषवेवाच्यम् न च मां योभ्यसूयति य इमम् परमम् गुह्यम् मद्भक्तेष्वपिस्यति भक्तिम् वै पराम् कृत्वा मामे वैशत्यसंशयः न च तस्मान्मनुष्येषु कश्चिन्मे प्रियकृत्तमः भविता न च मे तस्मात् अन्यः प्रियतरो भुवि अध्येष्यते चय इमम् धर्म्यम् संवादमावयो ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावाननसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणा कच्चिदेतच्छ्रुतम् पार्थ तुलैकाग्रेण चेतसा करचिदज्ञानसम्मोहप्रनष्टस्ते धनञ्जय अर्जुन उवाच नष्टो मोहस्मृतिर्लब्धा त्वत्प्रसादात्मयाच्युत स्थितोऽस्मि गतसन्देहः करिष्ये वचनम् तव सञ्जय उवाच इत्यहम् वासुदेवस्य पार्थस्य च महात्मनः संवादमि मम श्रौषम् अद्भुतम् रोमहर्षणम् सादाच्छ्रुतवान् एतद् गुह्यमहम् परम् योगम् योगेश्वरात्कृष्णात्साक्षात् कथयतः स्वयम् राजन् संस्मृत्य संस्मृत्य संवादमिममद्भुतम् केशवार्जुनयोः पुण्यम् हृष्यामि च मुहुर्मुहुः तच्च संस्मृत्य संस्मृत्य रूपमत्यद्भुतम् हरे विस्मयो मे महान् राजन्हृष्यामि च पुनः पुनः यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तदत्र श्रीर्विजयो भूतिर्धुवानीतिर्मतिर्मम हरिः ओम् तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे मोक्षसन्न्यासयोगो नाम अष्टादशोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः हरे नमः